ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम ओम ಯಾವುದು ಓಪನ್ ಆಗಲ್ಲ ಅಪ್ಪ. ಇದೇನಪ್ಪ ಇದು ಓಪನೇ ಆಗಲ್ಲವೇನು? ಹೇಗೆ ಮಾಡೋದು? ಎಲ್ಲಿಗೆ ಹೋಗೋದು? ಆ ಫ್ರಂಟು ಇಲ್ಲಿದೆ. ಓಂ ಪೂರ್ವಂ पूर्वम् ಅಂದರೆ ಹಸ್ತನಪಾಠೆ एवं विचारितं ತ್ರಯಃ ಆವಸತ ಇತಿ. ಕ್ಷಣಂತಿಷ್ಟ ಇದೇನು ಇನ್ನೂ ಅಡ್ಜಸ್ಟೇ ಆಗಲಿಲ್ಲ. ಇನ್ನೊಂದು ಮೈಕ್ ಈಗ ಅರೇಂಜ್ ಆಗ್ಬೋದು. ಸುಷುಪ್ತಿಂ ಸ್ಪಷ್ಟಮಭೂತ್ ಕಿಂ ತತ್ ಸುಷುಪ್ತಿವಿಷಯಕಃ पुनः पुनः ते सन्देहं कुर्वन्ति तस्य प्रतिवचनं दातव्यमेव. दातव्यमित्युक्ते तेषां दृष्टिदोषात् स्पष्टं नावगम्यते. सुषुप्तिमपि जाग्रदवस्था सदृशमेव प्रमातुरवस्थां मन्यन्ते. ಅಂದರೆ ಯಥಾ ಸ್ವಪ್ನಾವಸ್ಥಾಂ ಜಾಗೃತ ಪ್ರಮಾತುರ್ದೃಷ್ಟ್ಯಾ ಪಶ್ಯಂತಿ. ಹಲೋ, ಹೇಳುವುದಾ ಬೇಡವಾ ಈ ಪಾಯಿಂಟು? ಭಾಷ್ಯವೇ ಹೇಳಿಬಿಡ್ಬೋದಾ? ಓಕೆ. ಅಂದರೆ ನಿಮ್ಗೆ ಇಷ್ಟವಿಲ್ಲವೇನೋ ಅಂತ ಬಿಟ್ಬಿಡ್ತಾಯಿದ್ದೆ. ಸ್ವಪ್ನಾವಸ್ಥಾಂ ಯಥಾ ಜಾಗ್ರದೃಷ್ಟ್ಯಾ ಪಶ್ಯಂತಿ ಜಾಗ್ರದೃಷ್ಟ್ಯಾ ಪಶ್ಯಂತಃ ಜಾಗ್ರತು ಪ್ರಮಾತುರೇವ ಅನುಭವಂ ಮನ್ಯಂತೆ. ಜಾಗ್ರತು ಪ್ರಮಾತುಃ ಏವ ಅನುಭವಃ ಸ್ವಪ್ನಾವಸ್ಥಾ ಇತಿ. ತದಾ ತತ್ರ ದೋಷಃ ಸ್ಪಷ್ಟಮ್ ಅವಗತಃ. ಉಕ್ತಃ ಏವ ವಿಸ್ತರೇಣ ವಿಚಾರಿತಃ. ಜಾಗ್ರದೃಷ್ಟ್ಯಾ ದೃಶ್ಯಮಾನತ್ವಾತ್ ಜಾಗ್ರದೃಷ್ಟ್ಯಾ ಪಶ್ಯಂತಃ ಏವಂ ಮನ್ಯಂತೆ ಜಾಗ್ರತ ಪ್ರಮಾತೈವ ಸುಷುಪ್ತೌ ಭವತಿ ಇತಿ. किन्तु स्वानुभवदृष्ट्या, स्वानुभव इत्युक्ते अवस्थानुभवदृष्ट्या, अवस्थानुभवदृष्ट्या इत्युक्ते तिस्रः अपि अवस्थाः समानतया यः पश्यति स साक्षी. जाग्रत पक्षपाततया न द्रष्टव्यं. जाग्रत प्रमातृदृष्ट्या अथवा जाग्रत पक्षपातेन न द्रष्टव्यं. जाग्रत प्रमातृत्वमपि विहाय जाग्रत प्रमाता जाग्रद अवस्थायाम् अवस्थान्तर्गतः स्वयं तु चिन्मात्रः इत्युक्ते जाग्रत प्रमातृत्वमपि विहाय यो विद्यते साक्षिमात्रं. जाग्रत प्रमातृत्वमपि विहाय साक्षिमात्रेण विद्यते स एव जागरितं स्वप्नं सौषुप्तं च त्रयमपि समानतया प्रकाशयति. सः न जाग्रत पक्षपाती. जाग्रत पक्षपाती इत्युक्ते जाग्रत प्रमातृवेशेन स्वप्नं न गच्छति. जाग्रत प्रमातृवेशेन गच्छति अथवा जाग्रत प्रमातृवेशं विहाय स्वेन आत्मना स्वप्नं गच्छति. गच्छति इत्युक्ते स्वप्नं प्रकाशयति. तत्र साक्षिः त्रयाणाम् अवस्थानां तिसॄणाम् अवस्थानां साक्षी तिसृषु अवस्थासु न गच्छति. कुतः? अवस्थाः साक्षिणि कल्पितत्वात्. साक्षिणः युगपदेव तिस्रः अपि अवस्थाः पश्यति. युगपदेव पश्यति. अतएव सः क्रमेण न गच्छति. अवस्थातः अवस्थागमने कालो नास्ति. साक्षी अवस्थातः अवस्थागमने अवस्थातः अवस्थां गमने मध्ये कालो नास्ति. चलनमनपेक्षितम्. केवलम् अस्मद्दृष्ट्या उच्यते तथा गच्छति इति, किन्तु वस्तुतस्तु साक्षी प्रकाशकत्वात्
यथा जाग्रत् प्रकाशयति स एव प्रकाशकः स्वप्नमपि प्रकाशयति स एव सुषुप्तिमात्रेण तिष्ठति एवं किल। अतएव जाग्रत् प्रमातृवेषं विहायैव स्वप्नं प्रकाशयति। जाग्रत् प्रमातृवेषेण स्वप्नं नानुभवति। जाग्रत् प्रमातृवेषेणैव स्वप्नं न प्रकाशयति। जाग्रत् मनसा स्वप्नं न प्रकाशयति। जाग्रत् मनः विहाय तेन जाग्रत् मनः त्यजति जाग्रत् वेषमपि जाग्रत् प्रमातृवेषमपि त्यक्त्वा स्वप्नं पश्यति। पश्यति इत्युक्ते प्रकाशयति। तत्र स्वप्नवेषं पृथक् धारयति। स्वप्नप्रमातृत्वं विहाय स्वप्नप्रमातृवेषं विहाय स्वप्नप्रमातृवेषं धारयति। ते मन्यन्ते जाग्रत् प्रमातैव जाग्रद अंतःकरण समेतं जाग्रत् इंद्रियाणि मात्रं त्यजति। जाग्रत् ते मन्यन्ते ते मूलाविद्यावादिनः जाग्रत् इंद्रियाणि जाग्रत् देहञ्च त्यक्त्वा जाग्रत् मनसा इंद्रियरहित मनसा अंद्रे बाह्यमनः त्यजति अंतर्मनः भवति इति। बाह्यमनः इत्युक्ते इन्द्रियसमेतमनः इन्द्रियसहितमनः बाह्यमनः। अंतर्मनः इत्युक्ते इन्द्रियरहितम् अंतर्मनः। इन्द्रियरहितमनोमात्रेण सः प्रमातृवेषेण स्वप्नं गच्छति। स्वप्नं च कल्पयित्वा पश्यति इति तेषां प्रक्रिया। तत्तु स्पष्टं जाग्रदवस्थाम् आगत्य तेषां प्रक्रिया एवं कल्पिता इति स्पष्टं भाति। केन कथं स्वप्नतः स्वप्नावस्थात् पुनः जागरितम् आगम्य पुनः जागरितम् आगम्य जाग्रत् प्रमातृवेषेण स्थित्वा स्वप्नविषयकं विचारं करोति। तत्र स्वप्नविषयकं किमुच्यते कल्पनां करोति। कल्पना मीन्स् एक्स्प्लनेशन्। कल्पना इति एक्स्प्लनेशन् विवरणं स्वप्नविषयकं विवरणं ददाति। विवरणं कल्पनं। तत्र कारणकल्पनं कथं भवति इति केन कारणेन भवति आल् दट् इस् एक्स्प्लनेशन् वी आर् कालिङ्ग्। कथं भवति केन भवति एतत् सर्वस्य विवरणं कल्पनमुच्यते। सो कल्पन ಅಂದರೆ जाग्रत् प्रमातृ एव अंशतः जागरित अवस्थां विहाय अंशतः जागृत् प्रमातृत्वे वेषेणैव स्थित्वा गच्छति इति ते मन्यन्ते। तेन किं भवति स्वप्नावस्था जागरितावस्थान्तर्गता भवति। अवस्थानां तिसृत्वम् अवस्थानां त्रित्वं न सिद्ध्यति। तेन वयं मन्यामहे तिस्रः अपि अवस्थाः परस्परसम्बद्धाः न भवन्ति इति अस्माकं प्रक्रिया। अंशतो वा एकया अवस्थया अन्यावस्था अंशतो वा पूर्णेन वा न यथा कथञ्चित् सम्बद्धा अस्ति। सर्वा अपि अवस्थाः स्वतन्त्रतया साक्षात् साक्षिणी अध्यस्ताः। अवस्था यथा जाग्रत् साक्षात् साक्षिणी अध्यस्तं स्वप्नोपि तथैव साक्षात् अध्यस्तः तथैव सुषुप्तिरपि साक्षात् साक्षिणी अध्यस्ता। अतएव साक्षिदृष्ट्या दृश्यमाने तिस्रः अपि अवस्थाः समानतया पश्यति। न तु एकस्यां स्थित्वा तेन तद्वेषेण जाग्रद्वेषेण स्वप्नं न गच्छति। स्वप्नवेषेण वा जागरितम् अथवा एकस्य अवस्थातः अंशं गृहीत्वा अन्याम् अवस्थां न प्राप्नोति। यदा जागरितात् स्वप्नं गच्छति इव न तु गच्छति जागरितात् जागरितं विहाय स्वप्नं पश्यति एवं वक्तव्यं। जागरितं विहाय स्वप्नं पश्यति एवं तत्र गमनम् इति न वक्तव्यं।
यदि उच्यते चेदपि तत् लौकिकदृष्ट्या न तु गमनागमनं नास्ति तत्र, तथापि लौकिकदृष्ट्या इति शब्दः प्रयुज्यते, तत्र गमनं चलनमस्ति इति न मन्तव्यम्। अस्तु, गमनं चलनं मनसि भवति, गमनं चलनं मनसा क्रियते, किन्तु अत्र मनः अपि यदा त्यज्यते मनोरहितः साक्षिः साक्षिणि चलनं न भवति। साक्षि सदा प्रकाशरूपत्वात् तस्य चलनं न भवति। अतएव जागरितावस्थातः स्वप्नगमनमिव कल्पना मात्रमेव। तत्र जाग्रत् मनः अंशतः त्यक्त्वा अंशतः गृहीत्वा जाग्रत् प्रमातृवेषेण गच्छति इति केवलं जाग्रद्दृष्टिपक्षपात एव। अवगतं किल? जाग्रद्दृष्टिपक्षपातात् तथा उच्यते। तत्र दोषो भवति अनुभवविरुद्धः। द्वितीयश्च एकावस्था अन्यावस्था अन्तर्गतः स्वप्नावस्था जाग्रदवस्था अन्तर्गतो भवति। किन्तु अत्र तु शास्त्रदृष्ट्या अवस्थाविचारः कर्तव्यः, न तु लौकिकदृष्ट्या। शास्त्रं तु अवस्थानां परस्परनिषेधेनैव साक्षिस्वरूपनिर्धारणाय शास्त्रदृष्ट्या विचारः कर्तव्यः। अवस्थानां सर्वासाम् अवस्थानां सममेव साक्षिणि अध्यस्तत्वम् उपदिशति। अवस्थानां साक्षिणि सममेव अध्यस्तत्वम्। अतएव अवस्थाः एकावस्था अन्येन सम्बद्धा न भवति। अवस्थानां परस्परसम्बन्धो नास्ति। सर्वापि अवस्थाः स्वतन्त्राः इत्युक्ते अन्याश्रितो न भवति। अन्य अवस्थायाः अङ्गभूतो न भवति, अन्य अवस्थया सम्बद्धो न भवति। अन्य अवस्थायाः अङ्गभूतो न भवति, अन्य अवस्था स्वप्नावस्था जाग्रदवस्था अङ्गभूतो न भवति, जाग्रदवस्थायाः अंशभूतो न भवति, जाग्रदवस्थया सम्बद्धो न भवति, किन्तु स्वतन्त्र एव साक्षात् साक्षिणि दृश्यते। स्वतन्त्रतया साक्षात् साक्षिणि दृश्यते। अतएव तिस्रः अपि अवस्थाः साक्षात् साक्षिमात्रेण द्रष्टव्याः। यथा एवं दृष्टे तति स्वप्नस्तु स्वप्नप्रमाता साक्षात् साक्षिणि कल्प्यते, न तु जाग्रत् प्रमातैव स्वप्नं गच्छति। कुतः? जाग्रत् प्रमातारमपि विहाय, जाग्रत् प्रमातृत्वं सर्वथा विहाय जाग्रत् मनः जाग्रत् प्रमातृत्वं। कुतः? कारणं पश्य, जाग्रत् प्रमातुः स्मरणं स्वप्नकाले नास्ति। जाग्रत् प्रमातुः स्मरणं स्मरणमित्युक्ते ज्ञानं। जाग्रत् प्रमातुः स्मरणं स्वप्नकाले नास्ति। तेन ज्ञायते जाग्रत् प्रमाता सर्वथा त्यक्ता। जाग्रत् प्रमातृवेषः सर्वथा त्यक्त्वैव स्वप्नं पश्यति, स्वप्नं प्रकाशयति। अन्यच्च स्वप्नं जाग्रत् मनः अपि स्वप्नं न गच्छति। जाग्रत् मनः स्वप्नं गच्छति इति कुतो मन्यन्ते मूलाविद्यावादिनः अथवा लौकिकदृष्ट्या? लौकिकाः कुतो मन्यन्ते इत्युक्ते जागरितमागम्य स्वप्नपदार्थान् जागरितपदार्थैः तुलयति। तुलयित्वा केचन अनुभवाः जाग्रति विद्यमानपदार्थवत् सन्ति, जागृति विद्यमान पदार्थवत् जनवत् सन्ति इति मत्वा जागृत पदार्थस्य संस्कारादेव स्वप्नः कल्पितः इति कल्पयन्ति। किन्तु स्वानुभवे अहं संस्कारं नेष्यामि, संस्कारात् कल्पयामि इति अनुभवः कस्यचिदपि अस्ति किम्? जागृत संस्कारान् नयामि, जागृत संस्कारान् स्वप्नं नयामि, संस्कारैः अहं कल्पयामि स्वप्नम् इति न कस्यचित् अनुभवो अस्ति। तत्र विद्यमान स्वप्ने अनुभूयमान पदार्थाः जागरितेन तुलयन्ति इति। तुलनां जागृतपदार्थेन तुलनां आवहन्ति इति तावन्मात्रेण, साम्यम् आवहन्ति इति तावन्मात्रेण जाग्रत् प्रमातृपक्षपातत्वात् जाग्रत् मनसैव कल्पितानि इति जाग्रद्दृष्ट्या कल्पयति।
जाग्रत मनसैव कल्पितानि जाग्रत मनः एव अस्मात् जाग्रदवस्थातः संस्कारान् गृहीत्वा संस्कारान् आदाय तत्र गत्वा तैरेव संस्कारैः स्वप्नं कल्पयति इति मन्यते। किन्तु स्वप्नपदार्थः संस्कारैः कल्पितः इति न कस्यचित् अनुभवे अस्ति। जाग्रत पदार्थानां स्वमनसा कल्पितत्वं केनचित् अनुभूयते किम्? अहमिदानीं मनसा कल्पयामि इति संस्कारेण तत्र अनुभवकाले स्वप्नपदार्थं जाग्रद्वदेव मन्यते। स्वप्नपदार्थान् जाग्रत्काले जाग्रद्वद् मन्यते, अयं तु जाग्रदवस्थाम् अनुभवामि इत्येव मन्यते। एते पदार्थाः मनः कल्पिताः इति तत्र स्वप्ने अवस्थितस्य तादृश अनुभवो न भवति। स्वप्ने अवस्थितस्य अहम् एवं कल्पितोऽयं प्रपञ्चः मनसा कल्पितः अथवा संस्कारेण कल्पितः इति। अयं प्रपञ्चः कल्पितः न जाग्रत्वत् सत्यम् इति अनुभवो नास्ति, मनसा कल्पितः इत्यपि नास्ति, संस्कारेण कल्पयामि इति अनुभवोऽपि नास्ति। स्वप्नावस्थाः अनुभवकाले अहं ममैव मनसा अहमेव कल्पयामि इति अनुभवो भवति किम्? किन्तु मम मनसा कल्पिताः स्वप्नपदार्थाः इति जागरितावस्थाम् आगम्य कल्पयति, विवरणं ददाति, तथा विवरणं ददाति, तथा एक्स्प्लनेशन् करोति, तथा उपन्यस्यति। जागरितम् आगम्य जागरितप्रमातुः पक्षपातः स्पष्टः। तत्र अहमेव स्वप्नं गत्वा जागरितसंस्कारैः अहमेव तत् कल्पयित्वा स्वप्नं दृष्ट्वा पुनरागच्छामि इति मन्यते। तत् कथं? जागरितप्रमातुरेव स्वप्नं गतः इति अनुभवे अस्ति किम्? अथवा जागरितप्रमातारं सर्वथा त्यक्त्वा स्वप्ने अभिनवः एव प्रमाता अस्ति। जागरितप्रमातुरेव गच्छति इति जागरितम् आगम्य कल्पिता प्रक्रिया। कल्पिता प्रक्रिया मीन्स् गिवन् एक्स्प्लनेशन् एवं मन्तव्यं। कल्पिता प्रक्रिया इति एक्स्प्लनेशन्। कल्पिता प्रक्रिया इस् अ गिवन् एक्स्प्लनेशन्। एक्स्प्लनेशन् मीन्स् कथं भवति, केन कारणेन भवति इति। तत्र कारणोपन्यासः तत् प्रक्रिया इत्युक्ते प्रासेस् उपन्यासः, केन क्रमेण भवति इति। क्रमस्य उपन्यासः, कारणस्य कथनम्, एतद्वयं मिलित्वा एक्स्प्लनेशन् उच्यते। जागरितप्रमातृवेषेण स्थित्वा जागरितमागम्य जागरितपक्षपातत्वात् जागरितमेव सत्यं मत्वा जागरितपदार्थाः सत्याः भवन्ति, जागरितमनः सत्यं भवति, इदमेव मनः तत्र गत्वा अनेनैव मनसा स्वप्नं कल्पयामि इति मन्यते। किन्तु स्वप्नानुभवकाले जागरितमनः नास्ति, जागरितप्रमाता नास्ति, तत्र कल्पयामि इति बुद्धिर्नास्ति, तत्र साक्षात् अवस्थां पश्यामि जाग्रद्वदेव मन्यते। जागरितवत् प्रपञ्चं पश्यामि इति मन्यते न वा? जागरितप्रपञ्चं पश्यामि स्वप्नवदेव, जागरितमेव साक्षात् पश्यामि इति मन्यते। तत्र स्वप्ने जागरित अनुभव एव भवति। तत्र अयं स्वप्नः, अहं स्वप्नं पश्यामि, कल्पितं वा पश्यामि इति न कस्यचित् अनुभवो भवति। स्वप्नात् उत्थितस्य प्रबुद्धस्य तथा भवति। स्वप्नात् यदा प्रबुध्यते तदैव तत् स्वप्नत्वं मन्यते। स्वप्नस्य स्वप्नत्वम् अनुभवकाले नास्ति, प्रबुद्धस्यैव स्वप्नत्वव्यवहारः। स्वप्नत्वव्यवहारः कालिङ्ग् इट् स्वप्न, स्वप्नत्वव्यवहारः तस्य कल्पनं। व्यवहारः मीन्स् रेफरिङ्ग् इट्, टेकिङ्ग् इट् एस् ए स्वप्नस्य व्यवहारः। ऐ थिङ्क् यु अण्डर्स्टुड्। स्वप्नत्वव्यवहारः स्वप्नप्रपञ्चस्य स्वप्नात् प्रबुद्धस्य जागरितमागतस्य तस्य दृष्ट्या पश्यन् स्वप्नं किं मन्यते, जागरितदृष्ट्या कल्पितमिति स्वप्नमेव इति। स्वप्नस्य स्वप्नत्वम् उत्थितस्य कल्पनमेव न तु स्वानुभवानुसारेण उच्यते।
स्वप्नानुभवानुसारेण स्वप्नस्य स्वप्नत्वं न भवति। स्वप्नस्य अनुभवकाले स्वप्नस्तु अनुभवकाले इत्युक्ते अनुभवदृष्ट्या तत्र कालः इति नानीतव्यः। काल इति शब्दः तत्र वेदान्तशब्दः। कालः इत्युक्ते अनुभवः तावदेव। स्वप्नस्य स्वप्नानुभवदृष्ट्या जागरितमेव भवति। तर्हि स्वप्नशब्दः कथं? स्वप्नशब्दः जागरितपक्षपातेन प्रयुक्तः स्वप्नशब्दः, किन्तु स्वानुभवदृष्ट्या सोऽपि जागरितमेव। स्वानुभवदृष्ट्या सोऽपि अनुभवः जागरितमेव। एवं किल। अत एव जागरितमनसा कल्पितमिति। तत्र आदौ स्वप्नस्य स्वप्नत्वम् अथवा कल्पितत्वं नास्ति। मनसा कल्पयामि इति अनुभवो न कश्चन अस्ति। जाग्रत अनुभवानां संस्कारान् नयामि इत्यपि नास्ति। जाग्रत मनसा सम्बन्ध एव नास्ति। जाग्रत प्रमात इव तत्र नास्ति। जाग्रत प्रमातुः स्मरणं नास्ति। जाग्रत मनसः सम्बन्धो नास्ति। जाग्रत मनः जाग्रत प्रमातृत्वं सर्वथा विहाय, पूर्णतया विहाय, जागरित प्रमातृत्वं जागरित मनः पूर्णतया विहाय अभिनवम् अवस्थां पश्यति। जागरितवस्थया यथा कथंचित् संबद्धाम् अवस्थां न पश्यति। यत् स्वप्नावस्था मन्यते जागरित अवस्थया संबद्धां न पश्यति, किन्तु तत् सर्वथा विहाय अभिनवाम् एव अवस्थां पश्यति। स्वतन्त्राम् इत्युक्ते असंबद्धाम्, अनया जागरितया असंबद्धां स्वतन्त्रां पश्यति इति। कथं? स्वानुभवानुसारेण। स्वप्नानुभवं पश्य, साक्ष्यानुभवं पश्य, न तु जागरित प्रमातारं न आनय। जागरित प्रमातारं जागरित मनः त्यक्त्वा पश्य। जागरित मनः जागरित प्रमाता एतद्वयम् आनयति चेत् तद् जागृत पक्षपातः अथवा जागरित प्रमातृदृष्टिर्भवति। जागरित प्रमातृदृष्ट्या जागरित पक्षपातेन न द्रष्टव्यम्। एका अवस्था अन्यावस्थायाः पक्षपातेन न द्रष्टव्या। सर्वापि अवस्थाः स्वदृष्ट्या एव द्रष्टव्याः। यथा जागरितं जागरितदृष्ट्या पश्यामः, तथैव स्वप्नं स्वप्नदृष्ट्या, सुषुप्तिं सुषुप्तिदृष्ट्या। सर्वा अपि अवस्था, सर्वा भवन्ति ईच्, प्रत्येका। सर्वा इत्युक्ते प्रत्येका इत्यर्थः संस्कृते। तो सर्वा इत्युक्ते प्रत्येकापि अवस्था स्वदृष्ट्या द्रष्टव्या, न तु अन्यदृष्ट्या। अन्यदृष्ट्यापि दृश्यते, सा लौकिकदृष्टिर्भवति। पामराणां लौकिकदृष्टिर्भवति, न तु वेदान्तविचारदृष्टिः। वेदान्तस्तु शास्त्रदृष्ट्या, शास्त्रदृष्टि इत्युक्ते शास्त्रदृष्ट्या विचारार्थगृहीता। शास्त्रदृष्टि इत्युक्ते शास्त्रोपदेशेनैव इयं दृष्टिरायाति, स्वयं नायाति। स्वयं तु जागरितपक्षपातेनैव स्वप्नं सुषुप्तिं च पश्यति लौकिको जनः। लौकिकजनः जागरितदृष्ट्या स्वभावेन पश्यति, सा तु स्वाभाविकदृष्टिः। शास्त्रदृष्टिर्नाम शास्त्रस्य उपदेशेनैव इयं दृष्टिः आयाति, इयं दृष्टिं प्रतिपद्यते, लर्न्स्, अंडर्स्टैंड्स। इयं दृष्टिं सर्वा अपि अवस्था स्वदृष्ट्या एव द्रष्टव्या, न तु अन्यदृष्ट्या इति मनुष्यः स्वयं नावगच्छति, स्वभावेन नावगच्छति, शास्त्रोपदेशेनैव अवगच्छति। अत एव यावत् शास्त्रं न शृणोति तावत् स्वयं नावगच्छति। यावत् जागरितपक्षपातं परित्यज्य स्वप्नं पश्य इत्युक्ते एतत्तु शास्त्रोपदेश एव। अनेन शास्त्रोपदेशेन विना स्वयं तु स्वभावेनैव, बै न्याचुरल्ली स्वभावेनैव जागरितदृष्ट्यैव पश्यति। यावत् शास्त्रम् उपदिशति तावत् इयं दृष्टिः नायात्येव, न कस्यचित् आयाति। अत एव शास्त्रदृष्टिः शास्त्रोपदिष्टदृष्टिः उच्यते।
शास्त्रोपदेशेनैव साधकः अवगच्छति। शास्त्रं विना लौकिकदृष्ट्याम् एव तिष्ठति। सा दृष्टिः विनैव उपदेशं स्वभावेन आयाति सर्वेषां जनानाम्। अत एव स्वाभाविकदृष्टिः लौकिकदृष्टिः जागरितदृष्टिः इत्युच्यते। स्वाभाविकदृष्टिः जागरितदृष्टिः लौकिकदृष्टिः त्रयाणाम् एक एव अर्थः। लौकिकदृष्टिः जागरितदृष्टिः स्वाभाविकदृष्टिः त्रयाणाम् एक एव अर्थः। किन्तु शास्त्रीयदृष्टिः स्वानुभवदृष्टिः शास्त्रीयदृष्टिः स्वानुभवदृष्टिः इत्युक्ते लौकिकदृष्टिं विहाय तिसॄणाम् अवस्थानां समानानुभवेन द्रष्टव्यः। अयं तु यावत् शास्त्रं नोपदिशति यावत् शास्त्रं न शृणोति तावत् नावगच्छत्येव न कश्चनोऽपि पुरुषः। अत एव शास्त्रोपदेशादेव आत्मनि जनिता इयं दृष्टिः। तदा किं पश्य स्वप्नं स्वप्नदृष्ट्या पश्य स्वानुभवदृष्ट्या पश्य। अत एव अनुभवदृष्टिरुच्यते न तु जाग्रद्दृष्टिः। समानानुभवदृष्टिः सार्वजनिक अनुभवदृष्टिः स्वामिभिरुच्यते स्वामिपादैरुच्यते सार्वजनिक अनुभवदृष्टिः। सार्वजनिक अनुभवदृष्टिः इत्युक्ते यूनिवर्सल इंट्यूशन। सार्वजनिक अनुभवः इत्युक्ते स्वप्न जाग्रत् सुषुप्तीनां तिसॄणां समानतया दृष्टिः इत्युक्ते सर्वा अपि अवस्था स्वतन्त्रतया स्वानुभवदृष्ट्या जागरितं जागरितदृष्ट्या यथा पश्यति तथैव स्वप्नं स्वप्नदृष्ट्या सुषुप्तिं सुषुप्तिदृष्ट्या सर्वा अपि अवस्था स्वानुभवदृष्ट्यैव द्रष्टव्यः। अत एव स्वानुभवदृष्ट्या स्वानुभव इत्युक्ते तत्तत् अवस्थानुभव। स्वानुभवदृष्ट्या इत्युक्ते स्व इत्युक्ते जीवानुभव जागरित प्रमातुरनुभव इति नार्थः। स्वानुभव इत्युक्ते तत्तदवस्थानुभव। तत्तदवस्थानुभवेन सा अवस्था द्रष्टव्या। तत्तदवस्थानुभवेन यथा जागरितावस्था जागरितदृष्ट्या दृश्यते तथैव स्वप्नावस्था स्वप्नानुभवदृष्ट्या जागरितावस्था जागरितानुभवदृष्ट्या तथैव सुषुप्त्यवस्था सुषुप्त्यनुभवदृष्ट्या। यदा यदा तिस्रः अपि अवस्थाः स्वानुभवदृष्ट्या दृश्यन्ते तदा तस्य ज्ञानम् अन्यथा जायते। अन्यथा इत्युक्ते तस्य ज्ञानम् तस्य ज्ञानम् अन्यदेव भवति। अन्यथा इति न मन्तव्यम्। अन्यथा इत्युक्ते दोषो भवति विपर्ययो भवति। अन्यदेव ज्ञानं जायते। अन्यदित्युक्ते पूर्वस्मात् लौकिकदृष्टितः यद् ज्ञानं जातं ततो भिन्नं ज्ञानं जायते। लौकिकदृष्ट्या जाग्रद्दृष्ट्या स्वाभाविकदृष्ट्या लौकिकदृष्ट्या अथवा लौकिकदृष्ट्या अथवा जागरितदृष्ट्या अथवा स्वाभाविकदृष्ट्या यद् ज्ञानं जातं ततो अतिरिक्तं किमपि ज्ञानं जायते स्वानुभवदृष्ट्या। तथा सुषुप्तिं स्वानुभवदृष्ट्या पश्यति चेत् अद्वितीयमेव अस्ति। तत्र अवस्था बुद्धिर्नास्ति। अन्यतः आगतोऽस्मि इति नास्ति। अत्र अधुना मुख्य अंशः यदर्थम् एवं विस्तरेण चर्चा आरब्धा। यदर्थं सुषुप्तौ अविद्याप्रत्ययो अस्ति न वा एतस्य निर्णयार्थमेव एतावान् विस्तरेण चर्चा कृता। कतिपय प्रवचनेषु अतीतकतिपय प्रवचनेषु विस्तरेण चर्चा आनीता एतदर्थमेव अस्यैव निश्चयाय। एवं जागरितं जागरितदृष्ट्या स्वप्नं स्वप्नदृष्ट्या सुषुप्तिमपि सुषुप्तिदृष्ट्या एवं सर्वा अपि अवस्थाः स्वानुभवदृष्ट्या यदा पश्यति तदा किं भवति सुषुप्तौ न कश्चन प्रत्ययो अस्ति। सुषुप्तिः अव्यक्ता इत्यपि नास्ति। यथा जागरितात् स्वप्नं न जायते। जागरितं स्वप्नस्य कारणं न भवति। जागरितं स्वतन्त्रावस्था साक्षिणी अध्यस्यते। तथैव स्वप्नावस्था अनुभवकाले जागरितमिति सा अपि अवस्था साक्षात् साक्षिणी कल्प्यते। तथैव सुषुप्तिरपि साक्षात् स्वानुभवदृष्ट्या द्रष्टव्या। यथा स्वप्नावस्था जागरितस्य अंशो न भवति, जागरितेन सम्बद्ध एव न भवति।
विस्तरेण विचारितं खलु। स्वप्नावस्था जागरितेन सम्बद्धः न भवति। सम्बद्धः इत्युक्ते कीदृशसम्बन्धः? द्विविधः। जागरितस्य अंशो न भवति, जागरितस्य कार्यं न भवति। कार्यमित्युक्ते जागरितसंस्कारान् आनीय स्वप्नं कल्पयति इत्युक्ते जागरितस्य कार्यं भवति। जागरितमनः कारणं, जागरित स्वप्नावस्था कार्यम् इति। तत्र कार्यकारणसम्बन्धो नास्ति, अंशसम्बन्धोऽपि नास्ति। स्वप्नः जागरितस्य अंशो न भवति, कार्यं वा न भवति। अंशः न भवति, कार्यं वा न भवति। क्रमेण वा, कालक्रमेण वा जागरित अनन्तरं स्वप्नः, स्वप्नानन्तरं जागरितः इति पूर्वापरीभावोऽपि नास्ति। जागरितात् स्वप्नः न केनचिदपि न कथञ्चिदपि सम्बद्धः। जागरितस्य अंशो न भवति, कार्यकारणसम्बन्धोऽपि नास्ति, पूर्वापरीभावोऽपि नास्ति। साक्षात् साक्षिणी अनुभूयते स्वप्नः। एवं किल। सम्बन्धो नास्ति इत्युक्ते त्रिविधसम्बन्धो नास्ति। अङ्गत्वं नास्ति, स्वप्नस्य जागरित अङ्गत्वं नास्ति, कार्यकारणत्वं नास्ति, पूर्वापरीभावोऽपि नास्ति, क्रमोऽपि नास्ति। कुतः? जागरितात् जागरितस्वप्नयोः मध्ये कालो नास्ति। कुतः? जागरितावस्थायां यः कालः अनुभूयते स कालः जागरितावस्थान्तर्गतपदार्थेषु पदार्थविषये एव भवति। जागरितान्तर्गतपदार्थाः जागरितकाले अनुभूयन्ते, जागरितप्रमात्रा स कालः अनुभूयते। जागरितावस्थागतकालः जागरितप्रमात्रा अनुभूयते। अतएव जागरितप्रमाता यदा स्वप्नं नायाति, अतएव जागरितकालः स्वप्ने नायाति। स्वप्नगतकालः अन्यादृशः एव। स्वप्नगतकालः अन्यादृशः, जागरितकालः अन्यादृशः। अतएव उभयोः कालसाम्यं नास्ति। अयमपि विस्तरेण विचारितः पूर्वं ಮಾಡಿದ್ದೀವ ಮಾಡಲಿಲ್ಲವ? ಓಕೆ, ಮಾಡಿದನ್ ಚೇತ್ ಅಗ್ರೆ ಗಚ್ಚಾಮः। ಸೊ ಅದ एव जागरितस्वप्नयोः समानकालः। समान इत्युक्ते स एव कालो नास्ति, कालक्रमः न समानः। जागरिते यो भूतवर्तमान भविष्यत् रूप त्रिविध अंशरूपकालः अनुभूयते, स केवलं जागरित अवस्था सम्बद्धः एव। जागरित अवस्था प्रतिबद्धः एव, प्रतिबद्ध लिमिटेड टू दैट। अतएव जागरितकाले स्वप्नं नायाति। जागरित अवस्थां त्यजति, जागरित प्रमातारं त्यजति। यदा जागरित प्रमातारं त्यजति, जागरित कालः एव नानुभूयते। तत्र कालरहितः साक्षिरेव भवति। तस्मिन् साक्षिणि साक्षात् स्वप्नः अनुभूयते। अतएव स्वप्नकालः अन्यादृशः एव। एवं अयं तु स्वानुभवदृष्टि। स्वानुभवदृष्टि इत्युक्ते पूर्णानुभवदृष्टि। साक्षिदृष्टि अथवा पूर्णानुभवदृष्टि। पूर्णानुभवदृष्ट्या अथवा साक्षिदृष्ट्या दृश्यमाने सुषुप्ति किं भवति? सुषुप्तिस्तु साक्षिमात्रं। यदा जागरितप्रमातारं त्यजति, स्वप्नप्रमातारं त्यजति, स्वयं तिष्ठति। साक्षिमात्रस्य अवस्थानं सुषुप्तिरुच्यते। साक्षिमात्रमित्युक्ते अद्वितीयचैतन्यमात्रम्। अत्र समयो जातः। तत् अन्तिमविषयः वक्तव्यः। श्वः वक्ष्यामः, श्वोऽपि समयः अस्ति। अतएव सुषुप्तौ प्रत्ययत्वं नास्ति। तर्हि सुषुप्तिम् अव्यक्तं कथं मन्यते? एतद् वक्तव्यं। सुषुप्तिम् अव्यक्तं कथं मन्यते? सुषुप्ति स्वानुभवदृष्ट्या, न तु लौकिकदृष्ट्या। लौकिकदृष्टि, जागरितदृष्टि, स्वाभाविकदृष्टि। जागरितदृष्ट्या दृष्टे सति सुषुप्तिः जागरितस्य अव्यक्त इव भावति। स्वानुभवदृष्ट्या सुषुप्तिस्तु साक्षात् साक्षिमात्रं। साक्षि इत्युक्ते चैतन्यमात्रं। चैतन्यमात्रमिति अद्वैतं ब्रह्मैव। किन्तु लौकिकदृष्ट्या मन्यते जागरितात् सुषुप्तिं प्राप्तोऽस्मि। अहं तु वस्तुतः जागरितप्रमातैव सुषुप्तिं प्राप्तः, कञ्चित् कालं स्थित्वा पुनर्जागरामि, पुनर्जागरितमायामि इति मन्यते। यथा जागरितप्रमातैव स्वप्नं गत्वा, स्वप्नं कल्पयित्वा, स्वप्नं दृष्ट्वा अनुभूय पुनः जागरितं प्राप्नोमि इति यथा मन्यते, स एव जागरितप्रमाता। अहमेव सुषुप्तिं गच्छामि, कञ्चित् कालं तत्र निद्रामि,
निद्राम् अनुभूय पुनः स्वप्न जागरितमायामि इति जागरितप्रमाता स्वयं मन्यते अहं गच्छामि अहम् आगच्छामि इति। तद् जागरितदृष्ट्या सुषुप्तिः अव्यक्तमुच्यते। तत्र सुषुप्तिः अव्यक्तं कथमुच्यते? जागरितदृष्ट्या गच्छामि आगच्छामि इति। यथा स्वप्नं जागरितदृष्ट्या पश्यन् स्वप्नं कल्पितं मन्यते, किन्तु स्वानुभवदृष्ट्या न कल्पितं, स्वतन्त्रावस्था। एवमेव सुषुप्तिमपि समयो जातः, सुषुप्तिरपि जागरितात् गतस्य अनुभवः इति मन्यते। तत्र तु वस्तुतः जागरितात् गच्छामि यदा मन्यते सुषुप्तिः अनुभवो न भवति। अयं विषयः इतोपि किञ्चित् विस्तरेण विवरणं कर्तव्यम्। अत एव विस्तरेण उक्त्वा श्वः समापयामि। अत एव प्रत्ययत्वं स्वानुभवे नास्ति, किन्तु प्रत्ययत्वव्यवहारो अस्ति। सुषुप्तिविषयः अव्यक्तः, प्रत्ययो अस्ति, किन्तु प्रत्ययो नास्ति, प्रत्ययः अस्ति। कथं? प्रत्ययत्वम् अनुभवे नास्ति, किन्तु जाग्रद्दृष्ट्या व्यवहारे अव्यक्तत्वं प्रत्ययत्वम् अस्ति। किन्तु मूलविद्यावादिनः कथं ब्रुवते वयं कथं ब्रूमहे एतत् उभयोः तुलयित्वा भेदं वक्ष्यामि, श्वः वक्ष्यामि। ओम शान्ति शान्ति शान्ति। ಈ ಭೇದ ಸೂಕ್ಷ್ಮ ಭೇದ ಅವಗತವಲ್ಲವೇ? ಆಯಿತು.